ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। पूर्वपाठस्य भाष्यम् अहो अतिगम्भीरा दुरवगाह्या ततः एकवारं पठतु। केन पठ्यते? अहं पठामि। भवान् तु गतपर्याये अपि पठितवान् आसीत् खलु? अहं श्रवणं करोमि। आम्। अहो अधिगम्भीरा दुरवगाह्या विचित्रमाया च इयं यदयं सर्वो जन्तुः परमार्थसदत्तोऽप्येवं बोध्यमानोऽहं परमात्मेति न गृह्णात्यनात्मानं देहेन्द्रियादिसङ्घातमात्मनो दृश्यमानवै खडादिवत् मत्वेनाहम् अमुष्य पुत्र इत्यनुच्यमानोऽपि गृह्णाति। नूनं परस्य एव मायया मोहमुह्यमानः सर्वलोको भ्रमेति तथा च स्मरणं नाहं प्रकाशः सर्वस्य योगमाया समावृतः इत्यादि। ननु विरुद्धमिदमुच्यते मत्वा धीरो न शोचति न प्रकाशते इति च। नैतदेवम् असंस्कृतबुद्धेरविज्ञेयत्
मत्त्वन्न प्रकाशद इत्युक्तं दृश्यते तु संस्कृतया अग्र्या अग्रमि अग्रमिवाग्र्य अग्र्यातया एकाग्रतयो वेदयेत्येतत् अग्र्या अग्रिम अग्र्या इव अग्र्या अग्र्या अग्रमि अग्रमिग्रातया एकाग्रतया वेदयेत्येतत् सूक्ष्मया सूक्ष्मवस्तुनिरूपणपरया कैः सूक्ष्मदर्शिभिः इन्द्रियेभ्यः पराहृत इत्यादि प्रकारेण सूक्ष्मता पारम्पर्यदर्शनेन परं सूक्ष्मं द्रष्टुं शीलं येषां ते सूक्ष्मदर्शिनः तैः सूक्ष्मदर्शिभिः पंडितैरित्येतत्। एवं तेन पूर्वमन्त्रेण माता श्रुतिः अस्मान् सूचयतु अयम् आत्मा सर्वेषां कृते सहजतया अवगन्तुं न शक्यते। तस्य पृष्ठतः कारणं किं दर्शितं? माया द्वारा आच्छन्ना अस्ति। माया स्वयं कीदृशी अस्ति इति स्वरूपवर्णनमपि अत्र आचार्यैः कृतं। माया अतिगम्भीरा, दुरवगाह्या, विचित्रा इति मायायाः विशेषणानि सन्ति। अतिगम्भीरा इत्युक्ते यस्य गाम्भीर्यं गहनताम् अवगन्तुं सहजतया न शक्यते, न शक्नुमः इति अतिगम्भीरा। दुरवगाह्या, अतिगम्भीरा इत्यस्य एव अर्थः अत्र पुनः विशेषणेन प्रदत्तः। दुरवगाह्या, दुः दुस्तरेण अवगाहनं कर्तुं एषा या शक्यते इत्युक्ते माया अतिगम्भीरा अस्ति, ज्ञातुं न शक्यते इति नास्ति, परन्तु सहजतया ज्ञातुं शक्यते इत्यपि नास्ति। दुरवगाह्या अस्ति, पुनः विचित्रा अस्ति। विचित्रा इत्युक्ते यस्य चित्रस्य कल्पनां वयं कर्तुं न शक्नुमः तत् चित्रमपि दर्शयितुं शक्नोति। विचित्रा। एवं एषा या माया अस्ति, एतया मायया एव एषः आत्मा निगूढः वर्तते। वयं जानीमः मायायाः द्विधा शक्तिः आत्मानं निगूहति। प्रथमतया ब्रह्म परमात्मा यदस्ति, अहम इति मम स्वरूपतः अहम यत् तदेव अहम अहम इति रूपेण न गृहीत्वा अनात्मभिः सह स्वात्मानं गृह्णामि। तस्य पृष्ठतः कारणं किमस्ति? अज्ञानस्य आवरणं माया करोति, अतः आवरणरूपा माया। पुनः एकमेव द्वितीयं चैतन्यं, चैतन्यघन परमात्मा मात्रमेव अस्ति, तथापि तस्मिन् द्वैतं दर्शयति। जगत् सर्वं सृष्टिं तत्रैव दर्शयति। मायायाः एव कार्यम् एतत्। एषा माया विचित्रा अस्ति। अत्र उदाहरणतया भाष्यकारेण किं सूचितम्? आत्मनः विषये शास्त्राणि उपदिशन्ति। अयम् आत्मा अजोऽयं शाश्वतोऽयं नित्योऽयम् इति उच्यते। नायमात्मा प्रवचनेन लभ्यः, विचारेण लभ्यः। अयमात्मा अजः, अद्वयः, सत्स्वरूपः, चित्स्वरूपः, आनन्दस्वरूपः, एतत् सर्वमपि उच्यते। आचार्याः अपि तदेव बोधयन्ति।
उपदिशन्ति, परन्तु अस्माकं बुद्धौ तन्न प्रविशति। यस्मिन् विषये न कोऽपि वदति न केनापि उच्यते तत्सर्वम् अस्माकं मनसि शीघ्रं प्रविशति। किं तद? अहम् अमुकस्य पुत्रः, अमुकः पिता, अहम् अमुकः, देहादिकम् अधिकृत्य, देह संबंधान् अधिकृत्य न केनापि उच्यते, परन्तु वयम् अहंकारं स्वीकृत्य तदनु एव परिचयं कारयामः। एवं कथम एषा एतादृशी परिस्थितिः भवति, एषा स्थितिः भवति, तस्य कारणं किम्? एतदेव अस्ति यत् आत्मा एवं निगूढः अस्ति माया द्वारा। तर्हि किम्? आत्मानम् अवगन्तुं न शक्नुमः। निगूढः चेत् न दृश्यते इति अस्ति, तथा नास्ति। दृश्यते, दृश्यते तु अर्थात दृश्यते एव, पक्षांतरे, तु इति पक्षांतरे, दृश्यते एव। कथं दृश्यते? अग्र्यया बुद्ध्या, अग्र्यम अग्रम इव, अर्थात सर्व विषयेषु सर्वान् विषयान् एकत्र त्यक्त्वा केवलम् एकमात्रम् अयम् एषः या उपदेश विषयः अस्ति तम उपदेश विषयं परमात्मानम् एव बुद्धौ अग्रे स्थापयित्वा इति एकाग्रं कृत्वा, एकाग्रचित्तेन एकाग्रमनाः सन् एवं अग्रम अग्रम इव इत, अग्रम अग्रम इव इति अग्र्या, अग्र्यया अर्थात अग्रमिवित अग्र्या, तया अग्र्य अग्र्यया, अग्र्या इति शब्दः, पुनः तृतीयान्तम् अग्र्यया, तया अग्र्यया अर्थात एकाग्रतया, एकाग्र बुद्ध्या अयम् आत्मा अस्माभिः अवगन्तुं शक्यते। यत् निगूढः अस्ति तत् अस्माभिः ज्ञातुं शक्यते इत्यर्थः। के एवम् अवजानन्ति, के ज्ञातुं शक्नुवन्ति? सूक्ष्मदर्शिनः। सूक्ष्मदर्शिनः इत्युक्ते सूक्ष्मं द्रष्टुं शीलं येषां ते सूक्ष्मदर्शिनः। शीलम् इत्युक्ते स्वभावः, येषां स्वभावः एव तादृशः अस्ति, ये सूक्ष्मं पश्यन्ति। अस्माकं पुरतः पदार्थः प्राप्यते चेत् तस्य पदार्थस्य स्थूल विषयं प्रति अस्माकं दृष्टिः यदि न गच्छति, सूक्ष्मं प्रति यदि दृष्टिः गच्छति तर्हि सूक्ष्मदर्शी इति उच्यते। एवं जगति विद्यमानं सर्वमपि पश्यन्ति यद्यपि, परन्तु मूलं किं? दृष्टिः तत्र यदा गच्छति तदा सः सूक्ष्मदर्शी इति उच्यते। एवं सूक्ष्मदर्शिभिः पंडितैः एतत् एष आत्मा अवगम्यते इति उक्त्वा, यदा एतदेवम् उक्तं तदा इतः परम् अस्माभिः सूक्ष्मदर्शिभिः भवितव्यं खलु। अतः सूक्ष्मदर्शिभिः भवितव्यम् इत्युक्ते किम् इत्युक्ते तद् यत् ब्रह्म चैतन्यमस्ति, परमात्मा अस्ति, अस्माकम् आत्मा इत्युक्ते अहमेव तद् यत् अस्मि, तत् अस्माभिः ज्ञातव्यं, प्राप्तव्यम्। अतः तत् प्राप्ति निमित्तम् उपायम् अग्रिम मंत्र द्वारा सूचयति। अग्रिम मंत्रे वस्तुतः अग्रिम मंत्रः इत्युक्ते ध्यानमेव अस्ति, साक्षात् ध्यान प्रक्रिया एव अस्ति, लय प्रक्रिया अस्ति। लय प्रक्रिया द्वारा एवं इत्युक्ते यत्र अहम् इंद्रियैः सह, मनसा सह, बुद्ध्या सह अहम् इति वर्ते, तत्र इंद्रियाणि, इंद्रियाणां लयं कुर्मः। अहम् तत्र इंद्रियाणां लयं कृत्वा पुनः अग्रे इंद्रियेभ्यः परं
मनः अस्ति, अतः मनसः अपि लयः करणीयः। मनः लयं कृत्वा पुनः अस्माभिः अग्रे बुद्धिः, बुद्ध्या सह अहम् इति, अतः बुद्धेः अपि लयः करणीयः भवति। तो बुद्धिः इति व्यष्टिबुद्धिः अस्ति, तो व्यष्टिबुद्धेः समष्टिबुद्धौ लयः करणीयः। समष्टिबुद्धि इत्युक्ते साक्षात् ब्रह्म परमात्मा ब्रह्मा एव, अतः ब्रह्मा एव अस्ति प्रजापतिः हिरण्यगर्भः, तत्र पुनः हिरण्यगर्भः हिरण्यगर्भदेहः एव परमात्मनः एव सगुण रूपमस्ति, अतः तत्र तस्य सगुणात्मकस्य अपि लयः निर्गुणे परमात्मनि करणीयः शान्ते आत्मनि इति प्रक्रियां दर्शयति। एकवारं मन्त्रस्य उच्चारणं कुर्मः। आरम्भे एक शब्दात्मकः एक शब्दात्मिका संगति अस्ति, संगतिं पश्यामः। तत्प्रतिपत्त्युपायम् आह तत्प्रतिपत्त्युपायमाह तत्प्रतिपत्त्युपायम्, तस्य प्रतिपत्तिः तत्प्रतिपत्तिः, तत्प्रतिपत्तेः उपायः तत्प्रतिपत्त्युपायः, तं तत्प्रतिपत्त्युपायम् आह। आह इत्युक्ते अवोचत्, उक्तवान्। तत्प्रतिपत्तिः इत्युक्ते तदात्म प्रतिपत्तिः, यः अयम् आत्मा निगूढः इति उक्तं, तदात्म प्रतिपत्तिः। तस्य प्रतिपत्तेः, प्रतिपत्तिः इत्युक्ते ज्ञानं, प्राप्तिः, बोधः, तस्य बोधस्य ज्ञानस्य प्राप्तेः उपायं भगवान् अत्र अथवा माता श्रुतिः अत्र निर्दिशति। आचार्यः यमराजः निर्दिशति वा इत्यर्थः। मन्त्रम् उच्चारयामः। यच्छेत्वाङ्मनसि प्राज्ञः तद्यच्छेत् ज्ञान आत्मनि ज्ञानम् आत्मनि महति नियच्छेत् तद्यच्छेत् शान्त आत्मनि यच्छेत् वांग मनसि, मनसि इति छान्दस प्रयोगः अस्ति, मनसि इति प्राज्ञः तत् यच्छेत् ज्ञाने आत्मनि, ज्ञानम् आत्मनि महति नियच्छेत्, तत् यच्छेत् शान्ते आत्मनि इति पदच्छेदः। अन्वयः अपि सरलः एव अस्ति। प्रथमं प्राज्ञः इति पदं स्वीकरोतु। प्राज्ञः वाङ् मनसि नियच्छेत्, वाङ् मनसि यच्छेत्, तत् ज्ञाने आत्मनि यच्छेत्, ज्ञानम् आत्मनि महति नियच्छेत्, तत् शान्ते आत्मनि यच्छेत् इति अन्वयः। एकैकस्य पदस्य पदार्थं पश्यामः। प्रथमं प्राज्ञः,
प्राज्ञः इत्युक्ते विवेकी। यः अयं सूक्ष्मदर्शी इति, सूक्ष्मदर्शी यस्य कृते पदप्रयोगः पूर्वमन्त्रे कृतः सूक्ष्मदर्शिभिः। सूक्ष्मदर्शी, सूक्ष्मं द्रष्टुं यस्य शीलमस्ति, स्वभावः अस्ति, सः सूक्ष्मदर्शी विवेकी इति प्राज्ञः इत्यस्य अर्थः। प्राज्ञः, प्राज्ञः वाङ् मनसि यच्छेत्। वाङ् इति वाचा, वाणी इत्युक्ते इन्द्रियाणि। अत्र उपलक्षणमस्ति। एकस्य इन्द्रियस्य उल्लेखद्वारा दशेन्द्रियाणि अस्माभिः बोद्धव्यानि। इत्युक्ते पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि सर्वमपि कुत्र यच्छेत्? मनसि। अर्थात इंद्रियाणां लयः मनसि करणीयः इत्यर्थः। अतः मनसि वाङ् यच्छेत् इति। मनसि इत्युक्ते मनरूपवृत्तौ। वाङ् अर्थात इंद्रियाणि अथवा वाक्। वाङ् इति पदच्छेदं कुर्मः चेत् वाक्। वाक् अर्थात वागिन्द्रियम्। वागिन्द्रियं मनसि मनरूपवृत्तौ यच्छेत्। यच्छेत् अर्थात समर्पयेत्, स्थापयेत्। तत्, तत् इत्युक्ते तत् यत् मनः यस्मिन् वाक्इन्द्रियं स्थापितं तत्, तत् मनः ज्ञाने अर्थात प्रकाश रूप बुद्धौ। प्रकाश रूप बुद्धौ इति ज्ञाने प्रकाश रूप बुद्धौ आत्मनि अर्थात ज्ञाने आत्मनि। ज्ञाने आत्मनि इत्युक्ते प्रकाश रूप बुद्धि आत्मा। यतो हि अत्र तादात्म्यं बुद्ध्या सह अस्ति, अतः प्रकाश रूप बुद्ध्यात्मनि इत्यर्थः। बुद्धौ आत्मनि यच्छेत् इत्युक्ते स्थापयेत्। इदानीं बुद्धिं कुत्र स्थापयेत्? बुद्धिं, प्रकाश रूप बुद्धिं कुत्र स्थापयेत्? अतः ज्ञानम् इत्युक्ते बुद्धिं महति, ज्ञानं महति आत्मनि। महति आत्मनि, अत्र महति आत्मनि इत्युक्ते समष्टि बुद्धि। बुद्धि इति ज्ञाने आत्मनि इति प्रकाश रूप बुद्धौ। प्रकाश रूप बुद्ध्यात्मनि इत्युक्ते व्यष्टि बुद्धि। व्यष्टि बुद्धिं कुत्र स्थापयेत्? महति आत्मनि इत्युक्ते महति अर्थात समष्टि बुद्धौ। समष्टि बुद्धौ स्थापयेत् महति आत्मनि नियच्छेत्। नियच्छेत् इत्युक्ते स्थापयेत्। तच्च अर्थात समष्टि बुद्धिं पुनः शान्ते आत्मनि अर्थात तस्मिन् परावरे ब्रह्मणि स्थापयेत् इत्यर्थः। इति एकैकस्य पदस्य अर्थः। इदानीं भाष्यं पश्यामः, अनन्तरं तस्य अर्थविवेचनं कुर्मः। यच्छेत् नियच्छेत् यच्छेत् उपसंहरेत् उपसंहरेत् प्राज्ञः विवेकी विवेकी किं वाक् वाचं वाग् वाक् अत्र उपलक्षणार्था सर्वेषाम् इन्द्रियाणाम्
क्व मनसि मनसि इति छान्दसं दैर्घ्यम् क्व क्व मनसि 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 छान्दसं छान्दसं दैर्घ्यम् दैर्घ्यम् तच्च मनः यच्छेत् तच्च मनः मनः यच्छेत् यच्छेत् ज्ञाने प्रकाशस्वरूपे बुद्धौ आत्मनि ज्ञाने प्रकाशस्वरूपे प्रकाशस्वरूपे बुद्धौ आत्मनि आत्मनि बुद्धिः मन आदिकरणानि बुद्धिः बुद्धिः मन मन आदिकरणानि करणानि आप्नोति इति आत्मा प्रत्यक् तेषाम् करणानि करणानि आप्नोति आत्मा प्रत्यक्षेषाम् तेषां ज्ञानं बुद्धिम् ज्ञानं बुद्धिम् बुद्धिम् आत्मनि महति प्रथमजे नियच्छेत् आत्मनि महति प्रथमजे नियच्छेत् प्रथमजवत् स्वच्छ स्वभावकम् प्रथमजवत् स्वच्छभावकम् स्वभावकम् आत्मनः विज्ञानम् आपादयेत् इत्यर्थः आत्मनः विज्ञानम् आपादयेत् इत्यर्थः तं च महान्तम् आत्मानम् तञ्च महान्तम् आत्मानम् यच्छेत् शान्ते सर्वविशेषप्रत्यस्तमित रूपे यच्छेत् शान्ते सर्वविशेषप्रत्यस्तमितरूपे अविक्रिये सर्वान्तरे अविक्रिये सर्वान्तरे सर्वबुद्धि साक्षिणी मुख्य आत्मनि सर्वबुद्धिप्रत्ययसाक्षिणी मुख्य आत्मनि यच्छेत् यच्छेत् इति मंत्रस्य शब्दः अस्ति यच्छेत् इति क्रियापदं यच्छ धातुः अस्ति यच्छेत् यच्छेत् अर्थात् नियच्छेत् तत्र निउपसर्गपूर्वकं भगवता उक्तं यच्छेत् इति सामान्य प्रयोगः अस्ति नियच्छेत् इति विशेष प्रयोगः नितरां यच्छति इति नियच्छति अर्थात् नितरां नितरां अर्थात् संपूर्णतया सम्यक्तया नियच्छेत् नियच्छेत् इत्युक्ते उपसंहरेत् इत्युक्ते उपसंहारमेव कुर्यात् कः इति प्राज्ञः प्राज्ञः अर्थात् विवेकी किम् इति वाक् वाक् इति वाक् वाचम् द्वितीयान्तं वाचम् वाक् अत्र उपलक्षणार्था वाक् इति यदुक्तं तद् वाक् उपलक्षणार्थः अस्ति उपलक्षणार्थः वाक् इति स्त्रीलिङ्गे अतः उपलक्षणार्थः न चेत् उपलक्षणार्थमपि वक्तुं शक्यते स्म इन्द्रियमिति अर्थात् वागिन्द्रियमिति उपलक्षणार्थम् उपलक्षणमित्युक्ते इति एकम् उक्तम् एतद् उक्त्वा एतेन इन्द्रियेण सह अन्यानि यानि इन्द्रियाणि सन्ति तानि अपि अत्र परिगणनीयानि इत्यर्थः सर्वेषाम् इन्द्रियाणाम् उपलक्षणार्थः इत्युक्ते सर्वाणि इन्द्रियाणि ग्रहीतव्यानि इदानीं क्रोडीकृत्य अर्थं पश्यामः इत्युक्ते विवेकी प्राज्ञः वाक् इति वाचम् इति सर्वेषाम् इन्द्रियाणां विषये वाक् शब्द प्रयोगः कृतः इत्युक्ते सर्वाणि इन्द्रियाणि किं कुर्यात् सर्वेषाम् इन्द्रियाणाम् उपसंहारं कुर्यात् उपसंहरेत् यच्छेत् यच्छेत् इत्युक्ते नियच्छेत् नियच्छेत् इत्युक्ते नितरां सम्यक्तया पूर्णतया नियच्छेत् यच्छेत् स्थापयेत् इत्युक्ते उपसंहरेत् उपसंहारं कुर्यात् उपसंहारस्य अर्थः एव अस्ति
न पुनः तस्य पुच्छमपि अन्ते वर्तते इत्यर्थः। संपूर्णतया तस्मिन् समाप्तिः। अतः उपसंहारः यथा प्रस्तावना क्रियते इत्युक्ते आरम्भः क्रियते, उपसंहारः क्रियते इत्युक्ते यदुक्तं तत् सर्वं तत्र समापितम्, अनन्तरं पुनः तद्विषये वक्तव्यं न भवति इति उपसंहारः। अतएव अत्र इन्द्रियाणाम् उपसंहारः इत्युक्ते तानि इन्द्रियाणि सम्यक्तया अत्र स्थापितानि। कुत्र स्थापितानि इति मनसि अग्रे सूचयति तदनुसारम्। इत्युक्ते मनसि इन्द्रियाणां स्थापनं यदा उच्यते तर्हि एतस्य सम्बन्धः अपि अस्माभिः ज्ञातव्यः। इन्द्रियाणि यद्यपि स्वतन्त्राणि सन्ति विषयान् ग्रहीतुं, यथा चक्षुः रूपं गृह्णाति, चक्षुषः पुरतः यत्किमपि अस्ति तत् चक्षुः गृह्णाति एव, परन्तु गृहीतम् अपि वस्तु तदा एव बुद्धौ तिष्ठति यदा तस्य विषयस्य ग्रहणे इन्द्रियैः सह मनः अपि वर्तते। यदि मनः नास्ति तर्हि न ज्ञायते। अस्माकं सर्वेषाम् अनुभवः अस्ति। कदाचित् वयं गच्छन्तः भवामः, मार्गे बहूनि वस्तूनि दृश्यन्ते, सर्वमपि पश्यामः, परं स्मरणे किमपि न तिष्ठति, यतोहि मनः तैः विषयैः सह इन्द्रियैः सह न आसीत्। अर्थात् इन्द्रियैः सह विषयग्रहणे मनः तत्र न आसीत्। यदि मनः नास्ति चेत् किमपि नावगम्यते। अन्य अन्य मनाः बहवः यदा भवन्ति तिष्ठन्ति, समीपतः कः आगत्य गतः न ज्ञायते। अतः इन्द्रियैः सह मनसः आवश्यकता भवति। इदानीं केवलम् इन्द्रियाणि सन्ति, मनः पृथक् अस्ति, तदा इन्द्रियाणि मनसि स्थापितानि न सन्ति। एवं चेत् किं भवति? इन्द्रियाणि कार्याणि करिष्यन्ति, मनः यदा कदापि विषयान् ग्रहीतुं शक्नोति, परन्तु यदि इन्द्रियाणि मनसि एव स्थापितानि चेत् पुनः इन्द्रियाणि अन्यत्र कुत्रापि न गच्छेयुः। इत्युक्ते नेत्रे उद्घाटिते चेदपि नेत्रं विषयं रूपं न पश्यति, अपितु मनसि एव शान्ततया तिष्ठति। अतः एषा एव अवस्था ध्यानस्य आरम्भः भवति। एकाग्रचित्तता आरभ्यते, ततः एकाग्रता भवति। अतः इन्द्रियाणि सर्वाणि मनः, यतोहि इन्द्रियम् अधिकृत्य अहम् इदानीम्, आत्मा इदानीम् इन्द्रियम् अधिकृत्य यदा व्यवहरति, यदि इन्द्रियाणि मनसि स्थापयति तर्हि आत्मा मनसि अपि, मनः अपि आत्मानं विना न शक्नोति। सर्वेपि जडपदार्थाः एव सन्ति। तदा मनः अपि तस्मिन् समये तादात्म्यं प्राप्य अहं मनः अधिकृत्य व्यवहरामि। अतः मनसः विषये अपि तदर्थमेव अग्रे उच्यते। एवं चेत् सर्वेषाम् इन्द्रियाणाम् उपसंहारः विवेकी यच्छेत् कुर्यात्। क्व कुर्यात्, कुत्र? तदा उच्यते मनसि। मनसि इति छान्दसं दैर्घ्यम्। अत्र दीर्घता एषा या अस्ति, छान्दस प्रयोगः अस्ति। मनसि इति सप्तम्यन्तम् अस्माभिः अवगन्तव्यम् इति। इदानीं मनः अपि यथा इन्द्रियाणि अधिकृत्य तादात्म्यं, तदा अहं बधिरः, काणः इत्यादिकम् उच्यते खलु। अतः यथा कर्मेन्द्रियाणि अधिकृत्य हस्तविहीनः, पादविहीनः, अतः पादेन खञ्जः, हस्तेन लुञ्जः इत्यादि प्रयोगाः भवन्ति।
हस्तः नास्ति इति हस्तमधिकृत्य पादः नास्ति पादमधिकृत्य तदा तादात्म्यमिति कारणात्। परन्तु इन्द्रियाणि मनसि स्थापितानि, इदानीं मनसा सह तादात्म्यम्, अतः अन्योन्तर आत्मा इति उच्यते। तदनन्तर ततः तदनन्तरं तदनन्तरं तदनन्तरम् एवं चेत् मनः अपि मनसा सह तादात्म्यमस्ति। मनः अपि यथा इन्द्रियाणि विषयान् पश्यन्ति, मनः अपि विषयान् चिन्तयति। इन्द्रियाणि मनसि लयं प्राप्नुवन्ति, लयानि प्राप्तानि लयं प्रति गतानि सन्ति चेदपि अत्र स्थितिः का अस्ति? मनः विचारं करोति, संकल्प विकल्पं करोति, चिन्तनं करोति, विचारं करोति। अतः मनः यदा विचारं करोति विषयान् चिन्तयति। इदानीं मनसः अपि एकाग्रता आवश्यकी अस्ति। अतः अन्यान् सर्वान् विषयान् त्यक्त्वा मूलविषयं प्रति मनः आनेतव्यं भवति। तदर्थम् अग्रिमप्रक्रिया उच्यते किमिति? प्रकाशस्वरूपे बुद्धौ आत्मनि तच्च मनः यच्चेत् ज्ञाने, अर्थात ज्ञाने प्रकाश स्वरूपे, तच्च मनः यच्चेत् ज्ञाने प्रकाश स्वरूपे बुद्धौ आत्मनि, अर्थात आत्मा बुद्धिम अधिकृत्य बुद्ध्या सह तादात्म्यं प्राप्य इदानीम् अहम इति पद प्रयोगं यदा करोति तदा अहम कर्ता, अहम भोक्ता, अहम तेजस्वी, अहम बुद्धिमान, अहम मंदबुद्धिः इत्यादि रूपेण पद प्रयोगं करोति बुद्धिमधिकृत्य। इदानीं मनः यत् संकल्प विकल्प स्वरूपं मनः अस्ति तत् मनः बुद्धौ स्थापनीयम्। यतोहि मनसः पृष्ठतः बुद्धिः अस्ति, यथा इन्द्रियाणां पृष्ठतः मनः, मनसः पृष्ठतः बुद्धिः। अतः मनः बुद्धौ स्थापयेत्। बुद्धौ इत्युक्ते प्रकाश स्वरूपे बुद्धौ आत्मनि, तत्र मनः स्थापयति। एवं चेत् बुद्ध्या सह तादात्म्यम् अस्ति। अतः तत्र किं करणीयं? तदर्थं पुनः सूचयति बुद्धिः हि। बुद्धिः इत्युक्ते किम्? बुद्धिम् इदानीं भगवान् भाष्यकारः बोधयति बुद्धिः मन आदि करणानि आप्नोति। अतः बुद्धिः आत्मा, बुद्धिः आत्मा। आत्मा इत्युक्ते प्रत्यगात्मा, प्रत्यगात्मा इत्युक्ते तेषां सर्वेषां प्रत्यगात्मा। अतः प्रत्यक् तेषां, प्रत्यक् तेषाम् इत्युक्ते इन्द्रियाणां प्रत्यक् मनः, मनसः प्रत्यक् बुद्धिः। एवं चेत् मन इन्द्रियादीनां सर्वेषां प्रत्यक् का बुद्धिः इति। अतः मन आदि करणानि आप्नोति। आप्नोति इत्युक्ते मन आदि करणानि यस्मिन् तिष्ठन्ति, यस्मिन् आगतम् इति, तदेव अस्ति बुद्धिः। अतः बुद्धि एव आप्नोति इत्यस्मात् आत्मा। आत्मा इति पदस्य अर्थः आप्नोति इति आत्मा। अतः मन आदि करणानि कुत्र आप्नोति? बुद्धौ, तस्मात् बुद्धिरिति आत्मा इति उक्तम्। अतः बुद्धिरात्मा, बुद्धिरात्मा इत्युक्ते बुद्धिः एव तेषां सर्वेषां प्रत्यगात्मा इति, तेषां प्रत्यक् इति। इदानीं बुद्धि इत्युक्ते अस्माकं सर्वेषां व्यष्टिबुद्धिः। अतः व्यष्टिबुद्धेः परं समष्टिबुद्धिः अस्ति। तदर्थं दर्शयति ज्ञानम् अर्थात बुद्धिम् आत्मनि महति, महति आत्मनि इत्युक्ते प्रथमजे नियच्छेत्। प्रथमजः इत्युक्ते प्रथमजः एव महत्तत्त्वम् इति उच्यते। अर्थात व्यष्टिबुद्धिः समष्टिबुद्धिः इति द्विधा पश्यामः। एकैकस्य
वैयक्तिकं यदस्ति तदेव व्यष्टिरिति उच्यते। अर्थात मम उपाधिम अधिकृत्य मम बुद्धिः, भवतः उपाधिम अधिकृत्य भवतः बुद्धिः, भवत्याः उपाधिम अधिकृत्य भवत्याः बुद्धिः, एवं जगति ब्रह्मांडे सर्व प्राणिनाम उपाधिम अधिकृत्य बुद्धिः अस्ति। अतः सर्व प्राणिनाम उपाधिम अधिकृत्य एषा या बुद्धिः अस्ति सा बुद्धिः वैयक्तिक स्तरेण पश्यामः चेत व्यष्टि बुद्धिः एषा एव बुद्धिः समष्टि स्तरे एका एव बुद्धिः अस्ति। एका एव बुद्धिः उपाधि दृष्ट्या भिन्न भिन्न रूपेण अत्र उच्यते। एवं चेत् समष्टि बुद्धि इत्युक्ते सा समष्टि बुद्धि कस्य? हिरण्यगर्भस्य इत्युक्ते ब्रह्मणः। ब्रह्मणः इत्युक्ते प्रजापतेः। प्रजापतिरेव भिन्न भिन्न रूपेण अत्र भिन्न भिन्न उपाधिम् अधिकृत्य भिन्न भिन्न दृष्ट्या प्रतीयते इति। इत्युक्ते ब्रह्मा प्रजापतिः प्रथमजः इति उक्तम्। प्रथमजः इत्युक्ते प्रथमतया जातः इति प्रथमजः। अतः प्रथमजः यदस्ति तस्मिन् प्रथमजे तदेव उच्यते महति। महति अर्थात महत्तत्वे। तस्मिन् महत्तत्वे प्रथमजे बुद्धिं नियच्छेत्। व्यष्टि बुद्धि समष्टि बुद्धौ गता। इदानीं समष्टि बुद्धि अवतिष्ठति खलु। अतः समष्टि बुद्धिं प्रथमजं कुत्र स्थापयामः तदग्रे सूचयति। प्रथमजः इत्युक्ते प्रथमज प्रथमज इति प्रयोगः किमर्थं क्रियते? प्रथमजवत् स्वच्छ स्वभावकम् आत्मनः विज्ञानम् आपादयेत् इत्यर्थः। इत्युक्ते एतावता अस्माभिः किम् आपादनीयं भवति? अस्माकं बुद्धिः प्रकाशस्वरूपा इति उच्यते खलु। ज्ञानस्वरूपा एव बुद्धिः। ज्ञानस्वरूपा बुद्धिः इयम् एषा ज्ञानस्वरूपा या बुद्धिः अस्ति, प्रकाशस्वरूपा या बुद्धिः अस्ति, एषा प्रकाशस्वरूपा बुद्धिः एतस्यां बुद्धौ राग द्वेष रूप मालिन्यम, कर्म रूप मालिन्यम, कर्मफल भोग संस्कार रूप मालिन्यम एतत् सर्वम् अत्र एतस्यां बुद्धौ अस्ति इति कारणात् एषा बुद्धि स्वच्छा नास्ति। अतः बुद्धौ स्वच्छता आपादनीया भवति। स्वच्छता आपादनीया इत्युक्ते रागद्वेषादीनां निर्मूलनं करणीयं भवति। तदेव कर्मयोगादयः उच्यन्ते। अतः एषा या अस्वच्छा बुद्धिः इत्युक्ते स्वच्छा एव अस्वच्छा जाता अस्ति। अतः एषा बुद्धि स्वच्छीक्रियते। स्वच्छीक्रियते इत्युक्ते स्वच्छम् एव अस्वच्छम् इव प्रतीयते रागद्वेषादि कारणात्। अतः रागद्वेषादि निष्कासनेन एषा बुद्धि स्वच्छीक्रियते। परम् एतस्याः बुद्धेः यत् मूल रूपं समष्टि बुद्धि अस्ति सा समष्टि बुद्धि तो स्वच्छा एव। प्रथमजवत् यथा प्रथमजः परमात्मनः सृष्टि अस्ति तस्मिन् सृष्टौ तत्र रागद्वेषादयः न प्रवर्तन्ते न सन्ति। सृष्टिः प्रवर्तते तस्मादेव, परन्तु तस्मिन् रागद्वेषादयः न सन्ति इत्यर्थः। प्रथमजवत् स्वच्छ स्वभावकम् आत्मनः स्वच्छ स्वभावकं विज्ञानम् अर्थात स्वच्छ स्वरूपं यदस्ति तद् विज्ञानम् आपादयेत् इत्यर्थः। एतदर्थमुच्यते प्रथमजे नियच्छेत् इत्युक्ते अहं स्वच्छ शुद्ध नित्य शुद्ध बुद्ध मुक्त स्वभावः परमात्मा इति ज्ञातव्यम्। इदानीं देहम् अधिकृत्य देहः अस्ति चेदपि अहं मम स्वरूपं यदा अवगच्छामि तदा मम शुद्ध स्वरूपावगमनम् एव इदानीम् अत्र एतस्याः प्रक्रियायाः फलमस्ति इति। तं च महान्तम् आत्मानं, महान्तम् आत्मानम् इत्युक्ते प्रथमजम्
इत्युक्ते महत्तत्वं कुत्र यच्छेत् शान्ते आत्मनि। शान्ते आत्मनि इत्युक्ते सर्वविशेष प्रत्यस्तमित स्वरूपे। प्रत्यस्तमितम् अस्तमितम्। अस्तमितम् इत्युक्ते यथा सूर्यस्य अस्तमनं भवति अतः अस्तमितम् इति उच्यते। अस्तमितम् इत्युक्ते यत्र सर्वं स्थापितं, यत्र यस्य सर्वप्रतीतिः तत्र स्थापिता, इतः परं तस्य प्रतीतिः इत्युक्ते दर्शनं नास्ति। तदेव अस्तम् इति। अस्तम् इत्युक्ते यस्य स्वरूप अवस्थानं यस्मिन् तत्र गच्छति। अतः सर्वविशेषं प्रत्यस्तं। सर्वविशेष इत्युक्ते एतद् एव जगत् विशेष रूपेण अस्ति। अतः सर्वविशेष प्रत्यस्तम् इत्युक्ते किम्? इदानीं हिमालयः, नद्यः, पर्वताः, एतत् सर्वं किमस्ति? अदृश्यं भविष्यति, अदृश्यं भवति इति नास्ति। इत्युक्ते एतेषां मूलस्वरूपबोधः भवति। अधिष्ठानं यदस्ति तत् बोद्धव्यं भवति इति एकं। द्वितीयम्, अत्र मनः, बुद्धिः, देहः, स्थूलदेहः, सूक्ष्मदेहः, सूक्ष्मदेहान्तर्गतं मनः, बुद्धिः, एतत् सर्वं यदस्ति एतत् सर्वमपि विशेषमस्ति। एतत् सर्वविशेष निवृत्ति तत्र भवति। इत्युक्ते एतत् माया कार्यम्। माया कार्यम् इत्युक्ते माया द्वारा प्रकटितं सर्वं माया इति शब्द प्रयोग द्वारा एव मिथ्या इति कथनं सिद्धं भवति। अतः मिथ्यात्मकमस्ति इति। एवं यस्य स्वरूप बोध द्वारा अहम् इति बोध द्वारा सर्वविशेष प्रत्यस्तं भवति। इत्युक्ते सर्वे भेदाः यत्र अस्ताः अस्तं गच्छन्ति तादृश स्वरूपे तत्स्वरूपं कीदृशमस्ति? अविक्रियम्। अविक्रिये आत्मनि। अविक्रियम् इत्युक्ते भगवान् भाष्यकारः वदति तदेव सर्वान्तरम्। सर्वेषाम् अन्तरम् इत्युक्ते मयि विद्यमानं, भवति विद्यमानं, भवति विद्यमानं, भवत्यां विद्यमानं, सर्वपदार्थेषु विद्यमानं, समग्रस्य जडचेतन रूप जगतः अधिष्ठानं तदेव सर्वरूप अविक्रिये सर्वान्तरे। सर्वान्तरे विद्यते चेदपि अविक्रिय रूपेण एव अस्ति तस्मिन् अविक्रिये परमात्मनि। इत्युक्ते सर्वबुद्धि प्रत्यय साक्षिणी। सर्वेषां बुद्धि प्रत्यय साक्षी, बुद्धिवृत्ति साक्षी। वृत्ति इत्युक्ते ज्ञानं। सर्वेषां व्यष्टिस्तरे यत् प्रकाश रूपम् अस्ति, ज्ञानम् अस्ति, बुद्धि अस्ति, तस्य साक्षी यः आत्मा, मुख्यः आत्मा इत्युक्ते चैतन्य घन परमात्मा। यस्य कृते अहं ब्रह्मास्मि इति उच्यते, तत्त्वमसि इति उच्यते, प्रज्ञानं ब्रह्म इति उच्यते, तस्मिन् परमात्मनि ब्रह्मणि एतत् अपि। एतदित्युक्ते अन्ते सर्वम् एकैकं कृत्वा यत्र स्थापितं तदनन्तरं विद्यमानं तदपि कुत्र स्थापयेत? परमात्मनि शान्तस्वरूपे। यतो हि तत्र न विक्षेपः न क्रिया। इत्युक्ते अहं तदेव ब्रह्म अस्मि इति बोधः। ब्रह्म एव अहमस्मि, ब्रह्मैव अहमस्मि इति बोधः यत्र तदेव तस्मिन् परमात्मनि स्थापयेत् इति प्रक्रिया निर्दर्शिता। इत्युक्ते नेत्रे निमील्य अस्माभिः विचारः करणीयः भवति, चिन्तनं करणीयं भवति। इदानीं किमस्ति? देहमधिकृत्य वयं विचारयामः। यथा अहम् अमुकः, मम अमुकं नाम इत्युक्ते प्रसादः, सोनाली, गोपालन वा नील वा इति विवेकः वा
इति मम नाम अस्ति। इदानीं नाम अस्ति चेत् नाम इति किं? नाम इति देहस्य नाम अस्ति। देहः इत्युक्ते किं? देहः इत्युक्ते मायायाः कार्यमस्ति। स्थूलदेहः, स्थूलदेहः इत्युक्ते स्थूलदेहस्य उत्पत्तिः कस्मात् भवति? पंचभूतेभ्यः। अतः भौतिकमस्ति, भौतिकं देहः। पंचभूतानि इति किं? पंचभूतानि अपि एतानि उत्पन्नानि सन्ति। पंचभूतमपि कार्यमस्ति इत्युक्ते एकैकं भूतमपि एकैकस्य कृते कार्यं भवति, एकस्य कृते कारणं भवति। यथा पंचभूतेषु पृथ्वी अपि भूतमस्ति। पृथ्वी एषः देहः पृथ्वीमधिकृत्य, जलमधिकृत्य, अग्निमधिकृत्य, वायुमधिकृत्य, आकाशमधिकृत्य एषः देशः अभवत्। अतः देहः अभवत्। अतः देहः पांचभौतिकम् इति उच्यते। पंचभूतेषु अपि एकैकं भूतं यदा पश्यामः, एकैकं भूतं यदा पश्यामः इत्युक्ते पंचभूतेषु एकैकं भूतमपि यदा पश्यामः इत्युक्ते यथा पृथ्वी इति भूतं, पृथ्वी इति भूतं, पृथ्वी अपि कुतः उत्पन्ना अस्ति? पृथ्वी स्वयं कार्यमस्ति। पृथ्वी अपि जलाद् उत्पन्नः अस्ति। अतः जलम् इति पृथिव्याः कृते कारणं। पृथ्वी च जलं च परस्परं पश्यामः, भूतमेव, परन्तु कार्यकारणरूपेण अस्ति। तथैव जलमपि, जलमपि कार्यमस्ति, तस्य कारणमस्ति अग्निः। अग्निरपि भूतमेव, अग्निः अपि कार्यमस्ति, तस्य कारणमस्ति वायुः। वायुरपि भूतमेव, वायुरपि कारणं कार्यमस्ति, तस्य कारणमस्ति आकाशः। आकाशमपि भूतमेव। एवं एतानि सर्वाणि भूतानि परस्परं कार्यकारणरूपेण सम्बद्धानि चेदपि सन्ति तु भूतानि एव। एतः एव उत्पन्नः देहः, न केवलं स्थूलदेहः, सूक्ष्मदेहः अपि एतेभ्यः भूतेभ्यः एव जातः अस्ति। सर्वाणि इन्द्रियाणि, अन्तःकरणं, मनः, बुद्धिः सर्वमपि पञ्चभूतानामेव कार्यमस्ति। एवं चेत् एतत् सर्वं भूतं पंचभूतानि एतानि इत्युक्ते अन्ततो गत्वा आकाशः अपि कुतः उत्पद्यते? अतः मायोपहितात् चैतन्यात् आकाशः सम्भूतः अस्ति। इत्युक्ते चैतन्यं पुनः माया पुनः इति द्वयं पश्यामः चेत् माया त्रिगुणात्मिका माया एव पंचभूतरूपेण जाता अस्ति। इत्युक्ते रूपपरिवर्तनम् अस्ति, तद्रूपेण एव माया एव पंचभूतेन रूपेण, पंचभूतरूपेण यत् किमपि दृश्यते माया एव अस्ति। माया एव, मायायाः एव गुणरूपेण परिवर्तनं भगवद्गीतायां गुणत्रय विभाग योगे स्पष्टतया सूच्यते। एवं चेत् माया एव भूत सर्वभूत रूपेण वर्तते। इत्युक्ते यदा माया एव सर्वभूत रूपेण अस्ति तदा सर्वभूतेषु अस्माकं देहः, मनः, बुद्धिः अपि किमस्ति? माया एव अस्ति। अन्ततो गत्वा माया शक्तिः इति। एवं चेत् माया अपि शक्तिः परमात्मनः एव, अन्ततो गत्वा परमात्मा। यं परमात्मानम् अधिकृत्य माया ब्रह्माण्डस्य रचनां करोति, सः परमात्मा तु त्रिगुणातीतः, सर्वगुणरहितः, अविक्रियः, तदेव अहम् इति। एवं ममात्मस्वरूपबोधः इत्युक्ते तदर्थम् एव एषा प्रक्रिया अस्ति। प्रक्रियायाम् अत्र किं करणीयमस्ति? इन्द्रियाणि सर्वाणि मनसि, मनः च बुद्धौ, बुद्धिं च समष्टिबुद्धौ, समष्टिबुद्धिं च कुत्र? तस्मिन् परब्रह्मणि परमात्मनि स्थापनीया इति। समष्टिबुद्धि तत्र स्थाप्यते। एवं चेत् परमात्मा मात्रमेव, तदेव अहम्। अतः तदेव शिव केवलोऽहम् इति। तदेव एकः शिवः केवलः अहमिति।
एतदेवस्ति ध्यान प्रक्रिया। एवं प्रकारेण सर्वथा चिन्तनं करणीयम्। एतत् चिन्तनमस्ति एकाग्र्यम्। इन्द्रियाणि सर्वाणि एकत्रीकृत्य मनसि स्थापिता इति मनसः एकाग्रम्। इन्द्रियाणाम् एकाग्रम् मनसि। मनः पुनः मनसः एकाग्रम् कुत्र नेतव्यम्? बुद्धौ। बुद्धिं पुनः कुत्र? समष्टिबुद्धौ। समष्टिबुद्धि प्रथमजः यः इत्युक्ते सगुणसाकारः परमात्मा। सगुणसाकार परमात्मा अन्ततो गत्वा सः एव अविक्रियः अजः निर्गुणः निराकारः परमात्मा अस्ति। सः एव परमात्मा सगुण रूपेण प्रथमज रूपेण समष्टि बुद्धि रूपेण, सः एव परमात्मा व्यष्टि बुद्धि रूपेण, सः एव परमात्मा मन रूपेण, सः एव परमात्मा इंद्रियादि रूपेण विषयादि रूपेण देहादि रूपेण प्रतीयते। अंततो गत्वा देहादि रूपेण प्रतीयमानं सर्वं यत् तत् नश्वरं तन्न परमात्मा। परमात्मा तो नश्वरः नास्ति। परमात्मा तो कीदृशः अस्ति? ईश्वरः अस्ति। इत्युक्ते परमात्मनः नाशः कदापि न भवति। अविनाशी। अविनाशी एव नाशवन्तम् अथवा नाशवतः सर्वान् स्वीकृत्य एवं प्रकारेण अहं स्वात्मानं मम जन्म इति मृत्युरिति भविष्यति इति चिन्तितमासीत्। इदानीम् एतत् नैव तिष्ठति एतेन बोधेन इति प्रक्रिया अस्ति। एवं प्रकारेण एतेन मन्त्रेण एतत् सूचितं भवति। एकवारं मन्त्रं वदामः। यच्चेत्त्वां मनसि प्राज्ञः तद्यच्चेत् ज्ञान आत्मनि ज्ञानम् आत्मनि महति नियच्छेत् यच्चेत् शान्त आत्मनि एवं एतावता एतत् सर्वं बोधयित्वा इतः परं श्रुत्या मात्रा जनन्या पुत्रान् प्रति यत् वक्तव्यमासीत् सर्वम् उक्तवती। इतः परं किं करणीयम्? इदानीमपि यदि वयं न शृणुमः तर्हि दण्डं स्वीकृत्य अनन्तरं सुप्तः अस्ति उत्तिष्ठ कतिवारम् उक्तवती न अवगच्छति, अतः तर्जनमेव अवशिष्टं भवति। अग्रे इतः परमपि यदि अस्माकं निद्रा न गता चेत् श्रुतिमाता तर्जनं करिष्यति अग्रिममन्त्रद्वारा। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवाद स्वामी। धन्यवाद स्वामी जी। ओम धन्यवाद। धन्यवाद स्वामी। यत्रैव समापयामः। मया अहं बहिः अस्मि, किञ्चित् अग्रे गन्तव्यमस्ति। मिलामः।